ॐ अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। तस्मै श्रीगुरवे नमः। हरि ओम पूर्णमः। हरि ओम सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम गुरुचरणकमलेभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। हरि ओम। श्री राम जय राम जय जय राम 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 श्री राम जय राम जय जय राम। सर्वेभ्यो नमो नमः। अयि भो मित्राणि, सूर्य सिद्धान्तस्य कथम कथम मंदफल साधनम, कथम चलकर्ण साधनम, कथम शीघ्र शीघ्रफल साधनम क्रियते तत्संबंधी सूत्राणाम् आलोडनं हयसन्धिने अस्माभिः कृतम्। अनेन अनेन सम्पादनेन मन्त्रेण इत्युक्ते अनेन सम्पादनेन सूत्रेण यद् सारभूतं वर्तते तस्य प्रासंगिकता भवति न वा तद्विषये यदि अन्वेषयामः तदा प्रायः सर्वत्र एव तस्य प्रासंगिकता दृश्यते एव। अतः तत्र तेषां तेषां साधनं, तेषां सर्वेषां ग्रहाणां साधनम् अवश्यमेव अनेन प्रकारेण अस्माभिः क्रियते। तदा अत्र सर्वादौ भुजफलसाधनं, भुजफलसाधनाय भुजफलसाधनाय यत् स्पष्टा परिधिः वर्तते तस्यां स्पष्टा परिधिमाने भुज भुजस्य भुजज्यायाः गुणनं कृत्य भग्नांश विभाजिते सति तदा तद् भुज भुजज्यायाः फल धनुर्मान्दं भवेत्, लिप्तादिकं फलं भवेत्। अनेन अनेन प्रकारेण तस्य मन्दफलस्य ज्ञानं भवितुम् अर्हति। अत्र शीघ्रफलसाधने कश्चन पृथक् उपक्रमः भवति। यतोहि भौमादि पंचताराग्रहः दक्षिणाद् आरभ्य भवति। यतोहि मकरादि षड्राशिषु दक्षिणाक्रान्ति दक्षिणीगोलः वर्तते। वस्तुतः मकरादितः उत्तरायणम् अपि प्रारभ्यते, परन्तु तत्र कन्फ्यूजन नास्ति। अत्र यदि यदि अत्र मकरादितः यदि उच्यते तदा मकरादितः एव तत्र स्मरणे अस्ति। यदि कर्कादितः उच्यते तदा कर्कादि एव तस्य लक्ष्यं वर्तते। अतः तस्य आधारेण गणनायाः क्रमः अस्माभिः निर्धार्यते यत् कः क्रमः अत्र प्रचलति। अत्र एतस्मिन् प्रसंगे अत्र किंचित् लघु लैब वर्तते, परन्तु केन प्रकाशिता इति सम्यक्तया तस्य ज्ञानं न भवति। केवल खनन कृत्वा एव तस्य प्राप्तिः भवति। यदि तस्य प्राप्तिः न भवति चेत् तदा कथं रहस्यानां ज्ञानं प्राप्तुं शक्नुमः। अयि भो मित्राणि, चलकरणसाधनाय अत्र अत्र सूत्रं सर्वादौ विहितं। चलकण नाम शीघ्रफलमेव। शीघ्रफलं कोटिफलं केन्द्रे मकरादौ धनं स्मितं। मकरादि माने यदि केन्द्रं स्यात् तदा शीघ्रं कोटिफलं भवति। संशोध्यं तु त्रिजीवायां कर्कादौ कोटिजं फलम्। संशोध्यं तु त्रिजीवायां संशोधनं क्रियते।
तत्कादौ कौटिल्यं फलं भवति तदा तद्बाहुफलवर्गीक्यान् मूलं कर्णाचलाविदः तत्र तैः किं कृतं टिप्पणीपुस्तिकायां या या टिप्पणीपुस्तिका वर्तते तत्र यथा सूत्रे विहितं वर्तते तद्वदेव कर्तव्यम्। अत्र तद्बाहुफलवर्गक्यान् मूलं कर्णश्चलाविदः कर्णस्य ज्ञानाय बाहु बाहुज्यायाः गुणवर्गं कृत्वा न क्षमामि बाहुफलस्य ज्या कोटिफलस्य ज्या अनयोः वर्गयोः योगं कृत्वा वर्गमूलं यदि क्रियते चेत् कर्णचलाभिदः भवति तस्य मानम्। एवमेव खजादीनां शीघ्रफलानि कथं भवन्ति तेषां साधने किं सौविध्यं लभ्यते तद संबंधी एक बार महर्षि पाणिनीय वैदिक संस्कृत विश्वविद्यालय तत्र वर्तते। तत्र ये कुलपतयः वर्तन्ते तेषां सम्मुखे यदि गमनस्य इच्छा अस्ति चेत् तदा तत्र नोट् कारणीयम्। तिज्याभ्यस्तं भुजफलं चरणकर्णविभाजितं लब्धस्य चापं लिप्तादि फलं शीघ्रमिदं स्मृतम्। कुजादीनां ग्रहाणां शीघ्रफलानि कथं साधितानि तिज्याभ्यस्तं भुजफलं यद्वर्तते तिज्यामानेन अभ्यस्तं गुणनं क्रियते तदा चलकर्णविभाजितं तदा चलकर्णेन विभज्यते तदा लब्धस्य चापं तदा लब्धि या भवति चापात्मकं लिप्ता ज्ञानं शीघ्रमिदं स्मृतम्। तदा किं भवति लिप्तादि फलं यद् भवति तद् शीघ्रमिदं फलं स्मृतम्। अनेनैव मन्दफलशीघ्रफलसंस्कारयोः क्रमः कः भवति एतस्मिन् प्रसङ्गे उच्यते एतदाद्ये कुजादीनां चतुर्थे चैव कर्मणि मन्दं कर्मेकमर्केन्दोर् भौमादीनाम् अथोच्यते। एतदाद्ये कुजादीनाम् एत आदितः चतुर्थे चैव कर्मणि उक्तं मन्दं कर्मेकम् अर्केन्दो मन्दं यद् वर्तते मन्दं नाम मन्दफलं कर्म एकं मन्दं भवति अर्केन्दोः अर्थात् सूर्यस्य कृते मध्यमा गतिया अस्माभिः साधिता मध्यमा स्थितिः तत्र यदि एतस्य मानं यदि योज्यते तदा तदा केवल मन्दफलसंस्कारः तत्र भवति। मन्दफलसंस्काराय किम् अपेक्षितम् मन्दफलसंस्कारः सर्वादौ भावः अपेक्षितः। यदि अस्माकं भावः तादृशः भवति तदा कोऽपि सम्यक्तया अभिभाषणं कर्तुं शक्नुवन्ति। वस्तुतः प्रायः अधिकांश मम स्यूतः राकेशमहोदयानां पार्श्वे अस्ति। दीपदमन जी क्या कह रहे हैं? देखो, क्या हो गया? कुछ नहीं करते मन फल के बारे में। केवल सूर्य और चंद्रमा में कर्म एकम अर्केन्दोः केवल मंद फलमेव एकम फलम भवति भौमादीनाम् अथुच्यते भौमादीनाम् अधुना उच्यते। भौमादीनां कृते किं भवति शीघ्रं मान्दं पुनर्मान्दं शीघ्रं चत्वारि अनुक्रमात् शीघ्रं भवति फलं तदनन्तर मन्दफलं भवति पुनः मन्दफलं भवति पुनः शीघ्रफलं भवति चत्वारि अनुक्रमात् एतानि चत्वारीनि अनुक्रमेण भवति। ये क्रम है भैया, अरेंजमेंट है। सबसे पहले शीघ्र होगा फिर मंद होगा पुनः फिर मंद होगा शीघ्र होगा। तरी रूप क्या है
पश्यन्तु अत्र स्पष्टतया पश्यन्तु चतुर्चत्वारिंशत् श्लोक संख्यायां लिखितम् तत्र लिखितं मध्ये फलस्यार्थं मध्यग्रहे यः भवति तस्मिन् मध्यग्रहे शीघ्रफलस्य अर्थं संस्कारः क्रियते। शीघ्रफलस्य अर्थं किं संस्कारः तत्र भवति यतो हि शीघ्रफलं यथा अस्ति तद् महत् वर्तते अतः एतस्य समाधानाय कश्चन कर्मः कल्पनीयः। यतो हि मध्यमग्रहे शीघ्रफलं फलस्यार्थं योजनीयं तदा मान्दम् अर्धफलं तदा मान्दम् अर्धफलं कर्तव्यं। सर्वादौ मध्यम ग्रहे सबसे पहला जो संस्कार है वो शीघ्रफलार्थ का है। अब शीघ्रफलार्थ संस्कारेण ग्रह का भवति तस्य संज्ञा भवति शीघ्रफलार्थ संस्कृत ग्रह। अग्रे मान्दफलम अर्धफलम भवति। मान्दफलम अर्थात मंदफलम इत्यस्यापि अर्थं क्रियते। अर्थात यथा मानं भवति तस्मिन् माने भुज मंदफलस्य अर्धं कृत्वा ततः अपि अर्धं कृत्वा यद्किमपि प्रेषितं तद् मंदफलस्य अर्धं भवति। मध्यमग्रहे शीघ्रफलस्य अर्धं तदनन्तरं मंदफलस्य अर्धं पुनः मध्यमग्रहे मंदफलं सकलं मंदफलं शीघ्रप्रतिवृत्ते शकलं शीघ्रफलं संस्कारत्वेन क्रियन्ते। अत्र चिन्तनीयं वर्तते यत् अल्बर्ट् ऐन्स्टीन् महोदयः यः वर्तते तेषां मातायाः पार्श्वे विद्यालयात् कश्चन पत्रम् आगतं। तस्मिन् पत्रे यद् लिखितं कि अस्माकं प्रशासनं यद् वर्तते अस्माकं टीचर अस्माकं शिक्षकाः एते वर्तन्ते बहुविधाः कार्यं कुर्वन्ति एवं कुर्वन्ति। तदा मया किम् उपस्थापितं तया मया पृष्टं मम कृते अपि तथा कृतव्यं वा किमपि कृतव्यं। तदा तैः अल्बर्ट् ऐन्स्टीन् महोदयः किं भवति तेषां मातायाः पार्श्वे यदा पत्रम् आगतं तस्मिन् पत्रे लिखितं मम विद्यालयस्य पार्श्वे कोऽपि एतादृशः नास्ति तेषां पार्श्वे एतादृशं न्यूनं ज्ञानं भवति। तदा यदा माता पठति स्म तस्मिन् काले अल्बर्ट् ऐन्स्टीन् महोदयः तत्र आगतः। सः पृच्छति माता किमर्थं भवती रोदसी। तदा माता वदति तदा किमपि नास्ति बेटा समीचीनमेव विद्यालयात् पत्रम् आगतं यत् विद्यालये कोऽपि शिक्षकः तथा नास्ति यत् सः भवतः शिक्षकः भवितुम् अर्हति। अतः तत्र ये भवन्ति शिक्षकाः ते तथा योग्याः न सन्ति। अतः भवान् उत्कृष्ट बुद्धिमान् वर्तते। तदा इति उक्ता तं पत्रं कोशे स्थापितं। कोशे मया दिष्टं तदा महोदयायाः पार्श्वे अपि प्रेषितम्। क्या आचार्य जी कुछ कहना चाह रहे हैं? संकलन हो रहा है? सुन रहा हूँ। संकलन हो रहा है? नहीं अब क्या है उसमें अल्बर्ट आइंस्टीन को उसकी माँ कहती है कि बेटा ये स्कूल के शिक्षक इतने योग्य नहीं कि तुम्हें पढ़ा सके। और उस पत्र को रखती है। जब अल्बर्ट आइंस्टीन 23 वर्ष के हुए तो वह अचानक उनके हाथ पत्र लगा
तो वह चौंक जाते हैं। तस्मिन् हम्म, पत्रे यद लिखितम तद यथा मया ईरितं तदेव लिखितम्। हम्म, तदा तस्मिन् समये अल्बर्ट् ऐन्स्टीन् महोदय पठितं। तदा सः चिन्तयन्ति मम माता एवं किमर्थं वदति, यतो हि मम कृते महामूर्खः, लठः, शठः इति शब्दः मम कृते प्रयुक्तः। तदपि मातायाः आशीर्वादेन अहम् अद्य सैन्टिस्ट् भवामि। तदा तेन तेन तस्य सम्बन्धः कदाचित् भवितुमर्हति। अत्र लक्ष्यं किं वर्तते? अत्र लक्ष्यं वर्तते अल्बर्ट् ऐन्स्टीन् महोदयानाम् अल्बर्ट् ऐन्स्टीन् महोदयानां माता या वर्तते तेषां दर्शनमपि तस्मिन् प्रसङ्गे भवेत्। अन्यथा तेषां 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 स्थापनं टिप्पणीपुस्तिकायां लेखनीयं। कदा कदा तेषां योगः भवति, वियोगः वा भवतु। अल्बर्ट् ऐन्स्टीन् महोदयेन बहूनां प्रश्नानां समाधानम् अस्माकं सम्मुखे उपस्थापितं। वस्तुतः सः बहु उत्तमं वैज्ञानिकः आसीत्। सः सर्वदा चिन्तयन्ति वदन्ति च मम मम पार्श्वे यथा बुद्धिः वर्तते तदा तस्य आधारेण यत्किमपि प्राप्तुं शक्नुमः, तदा तस्य कृते मया प्रयासः न क्रियते। अब क्या कहते हैं भाई, जब कोई भी चीज है, जब मुझे सुलभता से पुस्तके सुलभ्यते तदा तस्य रटनाय अवसरः मया न दीयते। न मैं दीयते। क्यों रटूं ऐसी चीज जो मुझे सुलभता से पुस्तकों में मिल जाएगी? जी। तर्हि रटनस्य प्रयोजनमेव नास्ति तत्र। केवल सामान्य ज्ञानमेव भवेत्। सामान्य ज्ञानेनैव तद् सम्बन्धि ज्ञानं भवितुमर्हति। अत्र किं मध्यमग्रहे शीघ्रफलं यद् वर्तते तस्य अर्थं योजनीयं वा वियोजनीयं क्रियते। अग्रे वक्ष्यति पुनः शीघ्रफलार्थं संस्कारं कृत्वा मंदफलार्थ संस्कारः क्रियते। मंदफलार्थ संस्कारः तदा किं भवति? मध्ये मध्यम ग्रहे शीघ्रफलस्यार्थं संस्कारः, तदनन्तर मंदफलस्य संस्कारः, तदनन्तर एतेन आधारेण इत्युक्ते यदा प्रचलति तस्य आधारेण किमपि विशेषम् अस्माकं कृते दातव्यं वर्तते। तदा अच्छा। मध्ये शिखरफलस्यार्धं मान्द मान्दं मध्यफलं तथा मध्यग्रहे मन्दफलं संकृतं मध्यग्रहे मन्दफलं सकलं सग्रमेव च। अत्र चत्वारि क्रमेषु शीघ्रफलस्यार्धं मान्द मान्दफलस्यार्धं मन्दकर्णं मन्दफलं सकलं मन्दफलं शीघ्रं फलं च। अत्र अनेन अस्माभिः ज्ञायते यत् एतेषां चतुर्णां गणनायाम् एतेषां चतुर्णां प्रयोगः भवति। यतो हि एतेषां सम्यक् साधनेन एव ग्रहाः प्रकाशिताः भवन्ति। अतः एतेषां गणना पूर्वमेव अपेक्षितम्। अत्र किं यथा चतुर्णां क्रमः यथा अत्र निर्धारितः तदा अग्रे चलामः। यतो हि ये संस्काराः मन्दफलानां शीघ्रफलानां संस्काराः भवन्ति,
तेषाम् उपस्थापनं कथं भवेत् इत्यस्मिन् विषये उच्यते। अजादिकेन्द्रे सर्वेषां चक्रे मन्दे जगन्मणि इदं ग्रहाणां लिप्तादि ग्रहाणां ऋणमेव च उत्क्रमे अजादिकेन्द्रे सर्वेषां चक्रे मन्दे च कर्मणि धनं ग्रहाणां लिप्तादि पुण्ये ऋणमेव च अजादिकेन्द्रे सर्वेषां। यदि केन्द्रं सर्वेषां ग्रहाणां केन्द्रम् अजादि भवति, अजादि नाम मेषादारभ्य कन्यान्तं, तदा शीघ्रं मान्दं पुनः मान्दं, तदा किं भवति? शीघ्रं मान्दं पुनः मान्द्यम्। अत्र किं भवति? शीघ्रफलसंस्कारे मन्दफलसंस्कारे च यदि अजादि केन्द्रं स्यात् तदा ग्रहाणां धनम्। अरे भाई, यदि आप आजादी केंद्र है, आपका आजादी केंद्र कैसे पता चलेगा? पता चल जाएगा जब जब आपके पास देखोगे तो आपको पता चल जाएगा कि आजादी केंद्र कहाँ किस राशि अंश कला विकल्प है। जब आजादी केंद्र पता चल गया तो आपको सभी का शीघ्रफल और मंदफल संस्कार जो है उसमें प्रयोग करेंगे। मंदफल और शीघ्रफल के संस्कार में क्या प्रयोग करेंगे? अब देखिए, यहाँ पर अजादि केंद्रे यदि केंद्रम अजादि भवति, अजादि नाम लग्नादारभ्य षड्राशि अभ्यन्तरम, तदा पृथक गणा। यदि रात्रौ रात्रौ 10 वादनात् वा एकादश वादनात् यदि तत्र गणना क्रियते, तत्र अजादि केन्द्रस्य सर्वेषां शीघ्रे मान्दे च कर्मणि भवति धनम्। एवमेव लिप्तादि तुलादा ऋणमेव च ग्रहाणां लिप्तादि तुलादौ ऋणमेव च अत्र उच्यते। सामान्य नियमः अस्ति, मेषादारभ्य कन्यान्तं योगः, कन्यान्ताद् अन्तिमे तर्हि तत्र अपि तथैव प्रचलति। अजादि केन्द्रे सर्वेषाम्, अतः केन्द्रं सर्वादौ द्रष्टव्यम्। अजादि भवति वा तुलादि भवति। यदि अजादि भवति चेत् तदा तदा सर्वादौ शीघ्रे सर्वेषां शीघ्रे मान्दे च कर्मणि धनं ग्रहाणां लिप्तादि फलं भवति। तुलादौ ऋणमेव च, तस्य तुलादौ ऋणं भवति। भुजान्त संस्कारः भचक्र कलिकाभिस्तु लिप्ता कार्याग्रहवत्। एतावत् पर्यन्तमेव अत्र अद्य विरम्यते, यतोहि आरात्रौ विवाह उत्सवे अहम् आसम्, अतः तस्य प्रभावः कुत्र कुत्र मध्ये आगच्छति, तथा शनि निर्वहनं न भगवान भवति। यतोहि साक्षात् आगत्य कक्षां स्वीकरोमि। मम भगिनेयः विवाह उत्सवः सम्पन्नतां याति। तस्मिन् महोत्सवे माङ्गलिककार्ये एव अहं तत्र आसम्। तेषाम् उपरि भवत्सु आशीर्वादः प्रातःकाले एव मया श्रुतम्। अतः अद्यतनीय कक्षा अद्यैव विरम्यते, यतोहि अर्थस्य अनर्थः भवति इति मया त्रिवारम् अनुभूतम्। अतः अत्रैव अद्य विरम्यते। यदि कक्षा श्वः भविष्यति वा। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। सर्वेभ्यो नमो नमः। शुभरात्रि।